नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्धबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि नमामि गौरी प्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमाद नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्याथितं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रत्त नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथा गतिं लोक सदाशिवो यः आराधितो यश्च ददाति सर्व नमामि दानप्रियमिष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वर नन्दिनाथं पुत्रप्रियं तत् शिरसा नमामि।